अश्वं घोषयित्वासां मृडातीदृशे ॐ दधिक्रावन्नाकारशं जिष्णोरश्वस्य भाजनः सुरभिनमुखाकरत्प्रण आयोगंसितारिषतो अंगारकाय नमो नमः दध्नास्नपयामि ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पन्नः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अंगारकाय नमो नमः आज्येन स्नपयामि मधुवातारताजिते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुदोषमदमत्पार्थिवगोरजः मधुद्यौरस्तनः पिता मधमान्नो वनस्पतिर्मधमागमस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नपयामि ॐ स्वादुः पवस्व दिव्यादजन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमाम् अदाभ्यः शर्करजा स्नपयामि अधफलोदकस्नानम् ॐ याः फलनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगो हसः अंगारकाय नमो नमः ॐ याः फलनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगो हसः फलोदकस्नानं समर्पयामि शुद्धोदकस्नानम् ॐ आपोहिष्ठामयो भवस्तान ऊर्जे दधातुना महेरणाय चक्षसे यो वश्यवतमोरधस्तस्य भाजयते हनः विशतेरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयादजिन्वथा आपो जनयथा जनः शुद्धोदकस्नानं समर्पयामि अंगारकदेवता प्रीत्यर्थं कुङ्कुमाभिषेकाख्यं कर्म करिष्ये ॐ अग्निर्मूर्धा दिवः कगोत्पतिः पृथिव्या अयम् अपागुं रेतागुं सृजन्वति ॐ अग्निर्मूर्धा दिवः कगोत्पतिः पृथिव्या अयम् अपागुं रेतागुं सृजन्वति ॐ अग्निर्मूर्धा दिवः कगोत्पतिः पृथिव्या अयम् अपागुं रेतागुं सृजन्वति ॐ अग्निर्मूर्धा दिवः कगोत्पतिः पृथिव्या अयम् अपागुं रेतागुं सृजन्वति ॐ अग्निर्मूर्धा दिवः कगोत्पतिः पृथिव्या अयम् अपागुं रेतागुं सृजन्वति ॐ अग्निर्मूर्धा दिवः कगोत्पतिः पृथिव्या अयम् अपागुं रेतागुं सृजन्वति अंगारकाय नमो नमः कुङ्कुमाभिषेकं समर्पयामि शुद्धोदकस्नानम् ॐ आपोहिष्ठामयो भवस्तान ऊर्जे दधातुना महेरणाय चक्षुषे यो वश्यवतमोरधस्तस्य भाजयते हनः विशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयादजिन्वथा आपो